हृषीकेशं गूढकेशः परन्तपः न जोत्स्यायति गोविन्दम् मुक्त्वा त्रिशुं बभूवुः तमुवाच हृषीकेश पश्यन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोचानन् वशोचस्त्वं प्रज्ञवादश्च भाषसे गतासु न गतासूयश्च नानुशोचन्ति पंडितः नत्तेवाहं जातु नासं न त्वं नेमे जनाधिपः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर् धीरस्तत्र न मुह्यति मात्र स्पर्शस्तु कौन्तेय शीतोष्णसुखदुःखदः आगामापायिनो नित्यस् तन्तितिक्षस्व भारत।